स्वागतं सर्वेभ्यः। साहित्यदर्पणस्य पाठम् अनुवर्तयामः। पूर्वस्मिन् पाठे अस्माभिः लक्षणायाः द्वौ भेदौ उपादानलक्षणा लक्षणलक्षणा च तयोः अपि पुनः रूढिप्रयोजनभेदेन चत्वारः भेदाः। रूढौ उपादानलक्षणा, प्रयोजने उपादानलक्षणा, रूढौ लक्षणलक्षणा, प्रयोजने लक्षणलक्षणा इत्येवं रीत्या चतस्रः लक्षणाः दृष्टाः। इदानीं ताः चतस्रः लक्षणाः पुनः आरोपाध्यवसानाभ्यां प्रत्येकं ता अपि द्विधा इति पुनः तासां द्वैविध्यमुक्तं विश्वनाथेन। कथम्? आरोपाध्यवसानाभ्याम्। आरोपेण सहिता लक्षणा सारोपालक्षणा इत्युच्यते। अध्यवसानेन सहिता लक्षणा साध्यवसाना इत्युच्यते। तेन पूर्वोक्ताः चतस्रः लक्षणाः पुनः सारोपा साध्यवसाना भेदेन पुनः द्वैविध्यं भजन्ते। तेन अष्टौ भेदाः सञ्जाताः। तत्र प्रथमतया विवृणोति सारोपालक्षणां। विषयस्य अनिगीर्णस्य अन्यतादात्म्यप्रतीतिकृत् सारोपा स्यात्। विषयस्य अनिगीर्णस्य तत्र सारोपा साध्यवसाना लक्षणयोः किं भवति? विषयः भवति, विषयी च भवति। तत्र विषयः विषयी च शब्दतः यदि उच्येते तदा सारोपा भवति। यद्यपि विषयस्य उपरि विषयिणः आरोपः भवति, तथापि उभयोरपि शब्दतः निर्देशः भवति। तदेव उच्यते अनिगीर्णस्य। निगीर्णं नाम शब्दतः न उक्तमित्यर्थः। तत्तु साध्यवसानायां भवति, किन्तु अत्र अनिगीर्णः। विषयस्य अनिगीर्णस्य अन्यतादात्म्यप्रतीतिकृत्। अन्यतादात्म्यं नाम विषयिणा तादात्म्यप्रतीतिं या जनयति सा सारोपा इति अस्याः कारिकायाः अर्थः भवति। सारोपालक्षणां विवृणोति इयं कारिका। कारिकाभागः अग्रिमभागः साध्यवसानां वदति। इदानीं वृत्तिभागं पश्यामः। विषयिणा अनिगीर्णस्य विषयस्य तेनैव सह तादात्म्यप्रतीतिकृत् सारोपा इति अस्ति। विषयिणा अनिगीर्णस्य विषयः विषयं निगीर्णं न करोति, तिरोहितं न करोति। शब्दतः एव उच्यते विषयः अपि इति। विषयिणा अनिगीर्णस्य विषयस्य तेनैव सह, तेनैव इत्यस्य विषयिणा सह तादात्म्यप्रतीतिकृत् सारोपा। तादात्म्यप्रतीतिं जनयति। तादात्म्यप्रतीतिकृत् इत्यस्य तादात्म्यप्रतीतिपूर्वकप्रतीतिकृत् इत्यर्थः। तर्हि काव्यशास्त्रे अथवा काव्ये कथमस्य प्रयोजनं भवति, कथमस्य प्रयोगः भवति इति जिज्ञासा उदेति। किमर्थं सारोपालक्षणा उच्यते इति। तस्य प्रयोजनं वदति अग्रे। इयमेव रूपकालङ्कारस्य बीजम् इति। रूपकालङ्कारस्तु प्रसिद्धः अलङ्कारः, बहुत्र कविभिः बहुधा प्रयुज्यते। तादृशरूपकालङ्कारस्य मूलं भवति सारोपा लक्षणा। इदानीं तत्र कथं कार्यं करोति इति
सान्दर्भिकरूपेण किञ्चित् विवृणोमि। इदानीं मुखचन्द्रः इति अस्ति। तत्र मुखम् अन्यदेव, चन्द्रः अन्य एव। मुखचन्द्रयोः कदापि अभेदसम्बन्धः न भवति, भिन्नौ एव द्वावपि। तर्हि सामानाधिकरण्येन निर्दिष्टयोः अभेदसम्बन्धं विना अन्यसम्बन्धः न उच्यते। अतः मुखचन्द्रयोर्मध्ये अभेदसम्बन्धः एव वक्तव्यः भवति। तर्हि कथम् इत्युक्ते तत्र जगन्नाथपण्डितराजः रसगङ्गाधरस्य द्वितीयानने अस्य उत्तरं दत्तवान्। मुखं चन्द्रः इत्यत्र चन्द्रपदम् उपमानम्। उपमानपदस्य चन्द्रशब्दस्य अभिधया चन्द्र इत्येव अर्थः भवति। मुखशब्दस्य अभिधया मुखम् इत्येव अर्थः भवति। तदा किं क्रियते? उपमानपदात् चन्द्रपदात् लक्षणया सादृश्यसम्बन्धाधारेण मुखम् इत्यर्थं स्वीकृत्य मुखशब्दस्य मुखार्थेन चन्द्रशब्दस्य लक्ष्येण मुखार्थेन मुखरूपलक्ष्यार्थेन सह अभेदसम्बन्धं कल्पयित्वा तयोर्मध्ये अभेदः कल्प्यते। इत्येवं रीत्या तस्य परिहारः तेन दर्शितो वर्तते। अस्तु, इयमेव रूपकालङ्कारस्य बीजं भवति। तत्र पुनः उदाहरणानि दर्श्यन्ते। रूढौ उपादानलक्षणा सारोपा यथा अश्वः श्वेतो धावति। अस्माभिः पूर्वं कश्चन प्रयोगः दृष्टः, श्वेतो धावति इत्येव। अत्र अश्वः श्वेतो धावति इति प्रयोगः। अत्र कीदृशम्? अत्र हि श्वेतगुणवान् अश्वः अनिगीर्णस्वरूपः। अत्र विषयः कः? विषयः अश्वः। श्वेत इति विषयी, परन्तु विषयः अश्वः, विषयी श्वेतः, उभयोरपि शब्दतः उक्तिरस्ति। तेन अनिगीर्ण स्वरूपः विषयः, अतः सारोप। श्वेतगुणवान् अश्वः अनिगीर्णस्वरूपः स्वसमवेतगुणतादात्म्येन, स्वसमवेतं नाम अश्वे श्वेतगुणः समवायसम्बन्धेन वर्तते। अनेन किं भवति? तादात्म्यसम्बन्धः तत्र दर्श्यते, प्रतीयते। अतः इयं सारोपालक्षणा भवति। रूढिः एव एवं वर्तते इति हेतोः रूढिलक्षणा। तत्र प्रयोजनं किमपि नास्ति। प्रयोजनेपि अस्य उदाहरणं दर्शयति। एते कुन्ताः प्रविशन्ति। अत्र सर्वनाम्ना कुन्तधारी पुरुषनिर्देशात् सारोपात्वम्। अत्र सारोपालक्षणा कथं सङ्गच्छते इत्यत्र एवं विवृणोति। एते इति सर्वनाम यद्वर्तते तेन कुन्तधारी पुरुषाः निर्दिश्यन्ते। तेन कुन्तधारिषु पुरुषेषु कुन्ताः आरोप्यन्ते। अतः सारोपात्वम्। एवम् उभयत्रापि उपादानलक्षणा। तथैव लक्षणलक्षणायां रूढौ लक्षणलक्षणा सारोपा यथा कलिङ्गः पुरुषो युध्यते इति अस्ति। अत्र कलिङ्गपुरुषशब्दयोः आधाराधेयभावसम्बन्धः इत्युक्तम्। कलिङ्गः इति विषयः, पुरुषः इति विषयी।
कलिङ्गः पुरुषो युध्यते। तयोर्मध्ये आधाराधेयभावसम्बन्धः विषयविषयिणोः द्वयोरपि शब्दतः उक्तिरस्ति इति हेतोः सारोपा। इयमपि रूढिः, रूढौ एव एवं प्रयोगः भवति। पुनः प्रयोजने आयुर्घृतम् इति प्रयोगः। आयुः घृतम् इत्यत्र घृतस्य उपरि आयुः आरोपितम्। तेन घृतं विषयः, आयुः विषयी, विषयस्य उपरि विषयी आरोप्यते। केन सम्बन्धेन? कार्यकारणसम्बन्धेन। इदानीं घृतस्य सेवनम् आयुषः वर्धने कारणम् इति वदन्ति। अतः घृतसेवनेन आयुः वर्धते इति वक्तुं घृतमेव आयुः इति प्रयोगः अत्र कृतः। अत्र वर्तते कार्यकारणभावसम्बन्धः। घृतसेवनेन आयुः वर्धते इत्यनेन आयुः कार्यमिति ज्ञायते, घृतं कारणमित्यपि ज्ञायते। तेन तयोर्मध्ये कार्यकारणभावः सम्बन्धः। कार्यकारणभावसम्बन्धी आयुः तादात्म्येन प्रतीयते। घृतमेव आयुः इति तादात्म्यसम्बन्धेन प्रतीयते। किमर्थमेवम् उच्यते? घृतम् आयुषः कारणमित्येव वक्तुं शक्यते खलु। किमर्थमेवम् आयुर्घृतम् इति प्रयोगः क्रियते इत्युक्ते तदेव एतत् घृतमेव आयुः एतादृशप्रयोगेण अन्यवैलक्षण्येन अव्यभिचारेण आयुष्करत्वं प्रयोजनम् इति तस्य प्रयोजनं दर्शयति। अन्यवैलक्षण्येन घृतेन यथा आयुः वर्धते तथा अन्येन केनापि न वर्धते इति अन्यवैलक्षण्यं कस्य? घृतस्य। कुत्र? आयुषः वर्धने। एवम् अन्यवैलक्षण्येन अव्यभिचारेण, तत्र कुत्रापि व्यभिचारः नास्ति। घृतेन आयुः वर्धते इत्यत्र व्यभिचारः एव नास्ति। अवश्यमेव आयुर्वर्धनं करोति घृतम् इत्यपि अनेन सूच्यते। पुनः अन्यत् उदाहरणं दर्शयति। राजकीये पुरुषे गच्छति, राजासौ गच्छति इति। ನಮ್ಮ ಕಾರ್ಯಕಾರಣಭಾವಸಂಬಂಧೇನ अन्येपि प्रयोगाः एवं भवन्ति इति दर्शयति। इदानीं राजकीयपुरुषः गच्छति इत्यत्र राजासौ गच्छति इति प्रयोगः। राजकीयपुरुषे राजत्वम् आरोपितम्। तत्र मुख्यार्थ लक्ष्यार्थयोः सम्बन्धः स्वस्वामिभावसम्बन्धः। राजा स्वामी भवति, अयं सेवकः भवति, राजकीयः पुरुषः, तत्सम्बद्धः पुरुषः। तेन राजासौ गच्छति इत्यत्र स्वस्वामिभावलक्षणः सम्बन्धः भवति। पुनः अन्यदपि उदाहरणं दर्शयति। अग्रमात्रे अवयवभागे हस्तोऽयम् इति प्रयोगः। अग्रमात्रे अवयवभागे, इदानीं हस्तः नाम सम्पूर्णः हस्तः उच्यते। हस्तस्य अग्रभागः हस्तः इति नोच्यते, परन्तु हस्तस्य अग्रभागं दर्शयित्वा अयं हस्तः इति प्रयोगः क्रियते। हस्तस्य अग्रभागः विषयः, हस्तः विषयी। हस्तस्य अग्रभागे हस्तत्वम् आरोप्यते, हस्तः आरोप्यते। अत्र कः सम्बन्धः? अवयविभाव सम्बन्धः। अग्रहस्तः अवयवः भवति, हस्तः
अवयवी भवति। तथैव अन्येपि सम्बन्धाः भवन्ति। तत्रापि एकम् उदाहरणं दर्शयति। ब्राह्मणोऽपि तक्षासौ। वस्तुतः तक्षब्राह्मणयोः समानाधिकरण्यमेव नास्ति, तथापि ब्राह्मणोऽपि तक्षासौ। ब्राह्मणे तक्षत्वम् आरोप्यते। समानाधिकरण्यं नास्ति तयोः इति हेतोः तत्र मुख्यार्थवादः भवति। परन्तु इदं शब्देन असौ इति अस्ति खलु, ब्राह्मणोऽपि तक्षासौ, इदं शब्देन विषयनिर्देशात् सारोपात्वं भवति। असौ तक्षा, असौ इति नाम असौ शब्देन एष एव निर्दिश्यते। तर्हि प्रयोजनं किम्? एष ब्राह्मणः अपि तक्षा, नाम तक्षाः ते जनाः यत् कार्यं कुर्वन्ति तस्मिन् कर्मणि अस्य ब्राह्मणस्य अतिशयं नैपुण्यमस्ति। तेन नैपुण्यातिशयः एव अत्र प्रयोजनं भवति। एवमेव इन्द्रार्थासु स्थूणासु अमी इन्द्राः इति प्रयोगः। अत्रापि अमी इत्यनेन सर्वनाम्ना निर्देशः कृतः। इन्द्रनिमित्तकलक्षणः अत्र सम्बन्धः, नाम तादर्थ्यं तदर्थे अस्ति इति हेतोः। परन्तु अमी इति निर्देशः कृतः खलु, तेन विषयः न निगीर्णः, विषयः अपि शब्दतः उक्त एव। अतः सारोपात्वम्। तत्र प्रयोजनं किम्? एतादृशप्रयोगे किं प्रयोजनम् इत्युक्ते, स्थूणानामपि इन्द्रसदृश पूजनीयत्वं, तस्य द्योतनम् अत्र प्रयोजनं वर्तते। वस्तुतः इन्द्रः चेतनः, स्थूणा तु अचेतनः। तथापि तेन समानाधिकरण्यं तु न सिद्ध्यति। चेतनाचेतनयोः समानाधिकरण्यं तु न सिद्ध्यति, तेन मुख्यार्थवादः। परन्तु इन्द्रशब्दबोधार्थेन स्थूणार्थनिमित्तं समर्पणेन अत्र कीदृशी लक्षणा भवति? लक्षणलक्षणा भवति। मुख्यार्थस्य अत्र अन्वयः नास्ति वाक्यार्थे। अतः एवम् अन्यत्रापि लक्षणाप्रयोगाः व्यवहारेषुपि बहुधा क्रियन्ते। एवं रीत्या प्रयोगस्तु अस्माभिः लोकेपि दृश्यते एव। तदेव उदाहरणत्वेन विश्वनाथेन प्रस्तुतमस्ति। एवं सारोपालक्षणायाः स्वरूपं भेदाश्च निरूपिताः विश्वनाथेन। इतः परं साध्यवसाना लक्षणा, सा एव कारिका अनुवर्तते। निगीर्णस्य मता साध्यवसानिका इति। अत्र सारोपायाः या कारिका वर्तते, विषयस्य अनिगीर्णस्य अन्यतादात्म्ये प्रतीतिकृत सारोपा स्यात् निगीर्णस्य मता साध्यवसानिका इति अग्रिम कारिकाभागः। निगीर्णस्य साध्यवसानिका मता इति अन्वयः। तत्र पूर्वतनभागस्यापि अन्वयः अस्माभिः द्रष्टव्यः। तत्र विषयस्य अनिगीर्णस्य इति उक्तं खलु सारोपायां, तस्य एवम् अत्र अन्वयः ज्ञातव्यः अस्माभिः। विषयस्य निगीर्णस्य साध्यवसानायाम् अन्यतादात्म्य प्रतीतिकृत साध्यवसाना इति अन्वयः ज्ञेयः। निगीर्णस्य इत्यस्य कोऽर्थः? शब्दतः अनुक्तस्य इत्यर्थः। उदाहरणानि यदा दृश्यन्ते अस्माभिः तदा एतत् स्पष्टं भवति। निगीर्णस्य पुनः विषयस्य, विषयविषयिणोर्मध्ये निगरणं
कस्य भवति? विषयस्य भवति। केन भवति? विषयिणा भवति। विषयिणा विषयस्य निगरणं। तेन निगीर्णस्य पुनः विषयस्य अन्यतादात्म्यप्रतीतिकृत साध्यवसाना इति कारिकाभागस्य अर्थः उक्तः। अस्याः चतुर्षु भेदेषु रूढौ उपादानायां साध्यवसाना, प्रयोजने उपादानायां साध्यवसाना, पुनः लक्षणलक्षणायां रूढौ साध्यवसाना, लक्षणलक्षणायां प्रयोजने साध्यवसाना। एतासु चतुर्षु अपि पूर्वोदाहरणानि एव इति उक्तमस्ति। पुनः उदाहरणानि तु न दर्शितानि। तदेवम् अष्टप्रकारा लक्षणा। अग्रेपि लक्षणाभेदाः अनुवर्तन्ते। सादृश्येतरसम्बन्धाः शुद्धास्ताः सकला अपि सादृश्यात्तु मता गौण्यः तेन षोडश भेदिताः। सादृश्येतरसम्बन्धाः शुद्धाः ताः सकला अपि, सकलाः नाम अष्टौ लक्षणाः याः उक्ताः इदानीं, ताः सकलाः सर्वाः अपि शुद्धा गौणी भेदेन पुनः द्वैविध्यं तासां भवति। तेन आहत्य षोडश भेदाः सञ्जाताः। तत्र शुद्धा भेदाः कथं भवन्ति? सादृश्येतरसम्बन्धाः शुद्धाः इति स्पष्टतया उक्तमस्ति। सादृश्यात्तु मता गौण्यः। यत्र मुख्यार्थलक्ष्यार्थयोर्मध्ये सादृश्यसम्बन्धः भवति तत्र गौणीलक्षणा इति ज्ञेयमस्माभिः। यत्र सादृश्येतरसम्बन्धाः, सादृश्येतरसम्बन्धाः नाम केऽपि भवेयुः। संयोगः भवेत्, समवायः भवेत्, कार्यकारणभावः भवेत्, यः कोऽपि सम्बन्धः भवेत्। किन्तु सादृश्यसम्बन्धः यत्र भवति तत्र गौणी। सादृश्यं विहाय अन्यसम्बन्धाः यत्र भवन्ति मुख्यार्थलक्ष्यार्थयोर्मध्ये तत्र शुद्धा लक्षणाः सम्भवन्ति। एवं सादृश्येतरसम्बन्धाः शुद्धास्ताः सकला अपि सादृश्यात्तु मता गौण्यः। सकलाः नाम अष्टौ अपि लक्षणाः सादृश्यसम्बन्धात् गौण्यः भवन्ति, नाम गौणीभेदाः तासां सम्भवन्ति। ताः पूर्वोक्ताः अष्टभेदाः लक्षणाः। सादृश्येतरसम्बन्धाः कार्यकारणभावादयः। अत्र शुद्धानां पूर्वोदाहरणान्येव। यत्र सादृश्यसम्बन्धः नास्ति, आयुर्घृतम् इत्यादि उदाहरणानि दर्शितानि खलु, तत्र कार्यकारणभावादिसम्बन्धः वर्तते। तान्येव उदाहरणानि यानि भवन्ति तानि न दर्शितानि। अन्येषाम् उदाहरणानि दर्शितानि। रूढौ उपादानलक्षणा सारोपा गौणी। यथा एतानि तैलानि हेमन्ते सुखानि इति अस्ति। इदानीं तैलशब्दः तिलभवस्नेहरूपः नाम तैलशब्दः तिलात् उत्पन्नः इत्येव। वस्तुतः नारिकेलादिषु नारिकेलतैलम् इत्यादि प्रयोगाः ये भवन्ति ते उपचारेण प्रयुज्यन्ते, गौणप्रयोगाः ते। तैलशब्दः तिलानां विकारः इत्यर्थं वस्तुतः जनयन्ति, नाम तिलजन्य स्निग्धद्रव्यरूपं भवति तैलं। किं करोति? मुख्यार्थं नाम शक्यार्थम् उपादाय
तैलशब्दः तिलभवस्नेहरूपं मुख्यार्थम् उपादाय सर्षपादिषु सार्षपादिषु स्नेहेषु वर्तते। स्नेहः नाम तैलमित्यर्थः। सार्षपादिषु सर्षपतैलमपि भवति खलु। सर्षपविकारादि भवेषु विकारादिषु स्नेहेषु स्नेहद्रव्येषु तैलेषु लक्ष्यार्थेषु वर्तते। तैलशब्दस्य शक्यार्थः तिलविकारभवस्नेहद्रव्यम् तम् आदायैव सार्षपस्नेहरूपलक्ष्यार्थेषु प्रवर्तते इति तथाकरणेन आदिवृद्धव्यवहारात् प्रयोजन अननुसन्धानाच्च रूढित्वम्। अत्र प्रयोजनं नास्ति। वृद्धव्यवहारः नैरन्तर्येण एवमेव व्यवहारः वर्तते, अतः रूढिरेव, प्रयोजनं नास्ति। स्वसिद्धये परार्थ आक्षेपण उपादानत्वं लक्ष्यार्थेन मुख्यार्थस्य निगीर्णत्वाभावात् अत्र सारोपात्वम्। तत्र सुखाधानगुणसाम्यात् तैलानां तिलसर्षपादिभवानां गौणीत्वम्। सर्षपादितैलानां तिलभवत्व अभावः। इदानीं सर्षपतैलं सर्षपात् यत् तैलम् उत्पद्यते तत्तु तिलभवः न, तिलात् न जातं खलु, अतः मुख्यार्थबाधः। उभयोरपि स्नेहरूपत्वात् सादृश्यसम्बन्धः। अतः इदानीम् अत्यन्तं विषकलितयोः इत्युक्ते उपचारः इत्युक्तं खलु। उपचारो नाम कः? अत्यन्तं विषकलितयोः नाम भिन्नयोः पदार्थयोः सादृश्यातिशयमहिम्ना भेदप्रतीतिस्थगनमात्रम् उपचारः। भेदप्रतीतिस्थगनं न तु भेदस्थगनं। भेदप्रतीतिः यथा न भवेत् तथा प्रयोगः उपचारः इति उच्यते। तेन तैलशब्दः उपचारात् सार्षपस्नेहद्रव्येषु अपि वर्तते। उपचारेण मिश्रितत्वमेव गौण्या लक्षणं भवति। तेन अमिश्रितं यद् भवति ताः लक्षणाः शुद्धाः भवन्ति। इदानीम् अस्यैव प्रयोजने यथा प्रयोजने उपादानलक्षणा सारोपा गौणी इत्यस्य इदानीम् उदाहरणं दर्श्यन्ते। राजकुमारेषु तत्सदृशेषु च गच्छत्सु एते राजकुमाराः गच्छन्ति इति प्रयोगः। तत्र राजकुमारेषु राज्ञः पुत्रेषु तत्सदृशेषु तत्समानस्तरेषु जनेषु सर्वेपि आहत्य गच्छन्तः सन्ति। केचन राजकुमाराः सन्ति, केचन तत्सदृशाः सन्ति, परन्तु राजकुमाराः न। तथापि प्रयोगः कथं भवति? एते राजकुमाराः गच्छन्ति, सर्वानपि उद्दिश्य राजकुमाराः इत्येव प्रयोगः भवति। ये राजपुत्राः न तेषु अपि राजपुत्रत्वम् अत्र आरोप्यते। तत्सदृशानां राजकुमारत्वाभावः। राजकुमारेषु राजकुमारत्वमस्ति, परन्तु ये राजपुत्राः न सन्ति तेषु राजपुत्रत्वं नास्ति, राजकुमारत्वं नास्ति। तथापि एते राजकुमाराः गच्छन्ति इत्यत्र तेषु अपि ये राजपुत्राः न भवन्ति, न सन्ति, तेषु अपि राजपुत्रत्वम् आरोपितम्। किमर्थम् आरोपितं? कस्य आधारेण आरोपितं? सादृश्यसम्बन्धस्य आधारेण। राजपुत्रवत् तेषां वस्त्रवेषभूषणादि सन्ति, अतः एते राजपुत्राः इत्येव व्यवहारः क्रियते, सादृश्यं सम्बन्धः।
उज्ज्वलवेशादिप्रतीतिः तत्र प्रयोजनं भवति। एते इति एते राजकुमाराः गच्छन्ति इति उक्तं खलु। एते इति सर्वनाम्ना निर्देशेन मुख्यार्थस्य अनिगीर्णत्वेन अत्र सारोपात्वं भवति। राजकुमारशब्देन स्वार्थस्य अपरित्यागात् उपादानत्वम्। उपादानलक्षणायां मुख्यार्थस्यापि अन्वयः भवति खलु लक्ष्यार्थेन सह। तत्र कुन्ताः प्रविशन्ति इत्यत्र अस्माभिः यथा दृष्टं तथा उपचारतः एव तेषां सादृश्यकथनं कृतमिति हेतोः गौणीत्वमपि सङ्गच्छते। पुनः अग्रे रूढौ उपादानलक्षणा साध्यवसाना गौणी तस्य उदाहरणं दर्शयति। तैलानि हेमन्ते सुखानि इति। अत्र अनादिवृद्धव्यवहारात् तैलशब्दस्य तु पूर्वं यथा व्याख्यानं कृतं तदेव व्याख्यानम् अत्रापि ज्ञातव्यम्। अनादिकालादपि रूढौ एव तिलभवः इत्यस्य सादृश्यादेव सार्षपादिषु अपि तैलशब्दः प्रयुज्यते इति पूर्वं यदुक्तं तद्वत् सादृश्येण सार्षपादौ अपि प्रयोगात् रूढित्वं। प्रयोजनं तु नास्ति, एतादृशप्रयोगः रूढ्या एव भवति। तैलशब्देन तिलभवद्रव्यरूपशक्यार्थस्य त्यागः न क्रियते खलु। सार्षपादिषु गौणरूपेण प्रयोगः अस्ति, परन्तु तिले भवः इत्यस्य मुख्यार्थस्य त्यागः न भवति। तेन तैलशब्दस्य तिलभवः इत्यर्थस्तु वर्तते एव, तस्य अन्वयोऽपि भवत्येव। अतः विषयिणा लक्ष्यार्थेन मुख्यार्थस्य निगीर्णत्वात् साध्यवसानात्वं वर्तते। तैलानि हेमन्ते सुखानि गुणसादृश्यसम्बन्धेन गौणीत्वम्। वस्तुतः गौणी इति शब्दस्य स एव अर्थः गुणसम्बद्धत्वमिति। अग्रे गौर्वाहिकः इत्यत्र एष विचारः स्पष्टीकरिष्यते। प्रयोजने ताम् उदाहरति। राजकुमाराः गच्छन्ति। प्रयोगस्य वैलक्षण्यं तु भवद्भिः ज्ञायते खलु। कुत्रचित् एते इति प्रयोगः कृतः, कुत्रचित् एते इति प्रयोगः न कृतः। राजकुमाराः गच्छन्ति इत्यत्र सर्वनाम्ना निर्देशः नास्ति, अतः विषयः निगीर्णः विषयिणा। अतः साध्यवसानात्वम् अत्र सङ्गच्छते। पुनः अन्यदुदाहरणं रूढौ लक्षणलक्षणा सारोपा गौणी। तस्य उदाहरणं भवति राजा गौडेन्द्रं कण्टकं शोधयति इति। अत्र गौडेन्द्रः इति शब्दः यः वर्तते तस्मिन् कण्टकशब्दप्रयोगे प्रयोजनं नास्ति, रूढिः। कण्टकपदार्थस्य अचेतनस्य चेतने गौडेन्द्रे सामानाधिकरण्य निर्देशः वर्तते अत्र, परन्तु तत् न सिद्ध्यति इति मुख्यार्थवादः। सामानाधिकरण्यं तु न सिद्ध्यति। इदानीं कण्टकं किं करोति? दुःखं ददाति। कदाचित् पादे संलग्नं भवति, कदाचित् दर्भादिकं यदि वयं चयनं कुर्मः तदा हस्तेषु विद्धं भवति, एवमित्यादि। तेन दुःखदायित्वम् अत्र कण्टकेन सह तस्य सादृश्यसम्बन्धः। कण्टकं यथा दुःखं ददाति तथैव अयमपि दुःखं ददाति इति सादृश्यसम्बन्धेन अत्र भवति। तेन पादादिवेधेन पीडयति कण्टकं, तथैव गौडेन्द्रः अपि अन्यान् पीडयति।
कण्टकशब्दस्य प्रकृते स्वार्थत्यागात् लक्षणलक्षणात्वम् अत्र उपादानत्वं नास्ति। कण्टकशब्दः अत्र केवलं पीडादायक इत्येव इत्यस्मिन् लक्ष्यार्थे एव वर्तते। वस्तुतः यत् कण्टकम् इति वृक्षादिषु भवति सः मुख्यार्थः यः भवति अत्र तस्य अन्वयः नास्ति, केवलं दुःखदायित्वम् इत्येव। अतः मुख्यार्थः सम्पूर्णतया त्यज्यते इति हेतोः लक्षणलक्षणात्वम् अत्र भवति। आरोपविषयस्य गौडेन्द्रस्य निगरणं कृत्वा यदि प्रयोगः क्रियते राजा कण्टकं शोधयति इति, तदा अन्या लक्षणा भवति। अग्रे तदपि उच्यते तेन। प्रयोजने लक्षणायाः प्रयोजने उदाहरणं ददाति गौर्वाहिकः इति। गौर्वाहिकः इत्यत्र गोवाहिकयोः अभेदान्वयस्य अनुपपत्तिः, अतः मुख्यार्थबाधः। गवि गोत्वमस्ति, वाहिके वाहिकत्वमस्ति, कथं तयोः सामानाधिकरण्येन प्रयोगः भवति? न भवति। अत एव तयोः अन्वय अनुपपत्तिः मुख्यार्थबाधस्य हेतुः भवति। किन्तु सादृश्यसम्बन्धेनैव वाहिके गोत्वम् आरोप्यते। वाहिकः अत्र विषयः, गौः इति विषयी। सादृश्यं केन? के गुणाः तत्र सादृश्यस्य आधाराः भवन्ति इत्युक्ते जाड्यमान्द्यादि गुणाः। तेषाम् आधारेणैव सादृश्यं तयोर्मध्ये सम्बन्धः। वाहिकस्य जाड्यातिशयबोधनम् अत्र प्रयोजनं भवति। गोशब्देन स्वार्थस्य समर्पणं भवति। गौः इति यदस्ति तस्य मुख्यार्थः अत्र न अन्वेति। तेन लक्षणलक्षणात्वम्। आरोपविषयस्य वाहिकशब्दस्य निगरणम् अत्र नास्ति। गौर्वाहिकः इत्यत्र विषयः वाहिकः शब्दतः उक्तः, निगरणं नास्ति विषयिणा नाम गोशब्देन। अत एव अत्र सारोपात्वम्। जाड्यादि सादृश्यात् गौणी सादृश्यसम्बन्धः यत्र यत्र भवति तत्र सर्वत्र गौणी इति पूर्वमुक्तं, तेन गौणी लक्षण। एवं सर्वेपि अंशाः अत्र अन्वियन्ति। तत्र साध्यवसानायां नाम रूढौ लक्षणलक्षणा साध्यवसाना गौणी, तस्याः उदाहरणं दर्शयति। राजा कण्टकं शोधयति। पश्यन्तु अत्र गौडेन्द्रः इति शब्दः नास्ति। तेन अत्र आरोपविषयः कः? गौडेन्द्रः। गौडेन्द्रः कण्टकः इति कण्टकत्वं गौडेन्द्रे आरोपितमासीत् खलु पूर्वं, परन्तु अत्र आरोपविषयः गौडेन्द्रः विषयिणा कण्टकेन निगीर्णः। अतः साध्यवसानात्वम्। अन्यत् सर्वमपि पूर्वं यथा सारोपायाम् उक्तं तथैव समन्वयः ज्ञेयः। प्रयोजने उदाहरणं ददाति गौः जल्पति। अत्र कथं प्रयोगः? गौः जल्पति इत्युक्ते जल्पनं नाम वाक् व्यापारः। कथं गौः कर्तुं शक्नोति? केवलं मानवः एव कर्तुं शक्नोति। अतः गवि जल्पन असम्भवात् अत्र मुख्यार्थबाधः। तत्र तर्हि किमर्थम् एवं प्रयोगः क्रियते इत्युक्ते जाड्यादि सादृश्यमेव तत्र सम्बन्धः भवति। जाड्यस्य अतिशयबोधनं प्रयोजनं। गोपदेन स्वार्थस्य परित्यागः। गोत्वम् इति यदस्ति तदत्र न अन्वेति।
स्वार्थस्य परित्यागः क्रियते गोशब्देन, अतः लक्षणलक्षणात्वम्। आरोप्यमाणेन गोपदेन आरोपविषयः वाहीकः निगीर्णः इति हेतोः साध्यवसानात्वम्। वाहीकं दर्शयित्वा वाहीकः जल्पति इति नोच्यते, वाहीकं दर्शयित्वा गौः जल्पति इत्युच्यते। अनेन किं ज्ञायते? वाहीके गोत्वम् आरोपितम् इत्युक्ते न केवलम् आरोपितं परन्तु गोशब्देन वाहीकः निगीर्णः। अत्र वाहीक इति विषयशब्दः न उक्त एव, अतः साध्यवसानात्वम् अत्र सङ्गच्छते। अत्रापि जाड्यादिसादृश्यसम्बन्धादेव गौणी इति ज्ञेयम्। एवं लक्षणायाः षोडशभेदाः विश्वनाथेन निरूपिताः, उदाहृताश्च। तेन शुद्धायाः अष्टौ, गौण्याः अपि अष्टौ इति अष्टद्वैगुण्यात् षोडशभेदाः भवन्ति। इदानीं षोडशभेदानामपि सकृत् एकवारं तत् अवलोकनं कुर्मः। प्रथमतः शुद्धा, रूढिमती, उपादानलक्षणा, सारोपा। अस्य किम् उदाहरणम्? अश्वः श्वेतो धावति इत्येतद् उदाहरणं। द्वितीयं भवति शुद्धा, रूढिमती, उपादानलक्षणा, साध्यवसाना। तस्याः उदाहरणं किम्? श्वेतो धावति। शुद्धा, रूढिमती, लक्षणलक्षणा, सारोपा। कलिङ्गः पुरुषो युध्यते इति तस्य उदाहरणम्। शुद्धा, रूढिमती, लक्षणलक्षणा, साध्यवसाना। उदाहरणं भवति कलिङ्गः साहसिकः। गौणी, उपादानलक्षणा, सारोपा। एतानि तैलानि हेमन्ते सुखानि इति उदाहरणं। गौणी, रूढिमती, उपादानलक्षणा, साध्यवसाना, तैलानि हेमन्ते सुखानि। गौणी, लक्षणलक्षणा, सारोपा या भवति तस्याः उदाहरणं भवति राजा गौडेन्द्रं कण्टकं शोधयति इति। गौणी, रूढिमती, लक्षणलक्षणाय साध्यवसाना भवति राजा कण्टकं शोधयति। शुद्धा, प्रयोजनवती, उपादानलक्षणा, सारोपा। एते कुन्ताः प्रविशन्ति। शुद्धा, प्रयोजनवती, उपादानलक्षणा, साध्यवसाना, कुन्ताः प्रविशन्ति। शुद्धा, प्रयोजनवती, लक्षणलक्षणा, सारोपा, आयुर्घ्रतम्। शुद्धा, प्रयोजनवती, लक्षणलक्षणा, साध्यवसाना, गंगायां घोषः। गौणी, प्रयोजनवती, उपादानलक्षणा, सारोपा। एते राजकुमाराः गच्छन्ति। गौणी, प्रयोजनवती, उपादानलक्षणायाः साध्यवसाना उदाहरणं भवति राजकुमाराः गच्छन्ति। गौणी, लक्षणलक्षणायाः, प्रयोजनवती, लक्षणलक्षणायाः सारोपा, गौर्वाहीकः इति। गौणी, प्रयोजनवती, लक्षणलक्षणा, साध्यवसाना, गौर्जल्पति। एवं रीत्या लक्षणायाः षोडश भेदाः सोदाहरणं निरूपिताः विश्वनाथेन। अग्रे गौणलक्षणाविषये मतत्रयं यदस्ति तस्य विचारः प्रस्तूयते विश्वनाथेन। मम्मटाचार्येणापि एष विचारः प्रस्तुतः वर्तते काव्यप्रकाशे। तद्विषये वयम् अग्रिमपाठे विचारयामः। सोदाहरणं तदपि निरूपितमस्ति। पुनः तेषु मतेषु किं मतं साधु इत्यपि तत्र निर्णयः क्रियते। एतान् सर्वानपि विचारान्
अग्रिमपाठे वयं पश्यामः। धन्यवादाः सर्वेषां कृते।